शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते। व्यासं वैष्णवतारं शक्ते बौद्धमकल्मषं पराचरात्मजं वन्दे सुखदातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय सुप्ताय नित्याय परमात्मने सतैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनाश्च सर्वसः युधिष्ठिरः सान्त्वनवं पुनरेवाप्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं सुवन्दकं कमच्छन्द प्राप्नुयुर्मानवाशुभं। को धर्मः सर्वधर्माणां भवतः परमो मदः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यं च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मदः यत्भक्त्या पुण्डरीकाक्षं सवैरचेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महत्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो वयः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यानि पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयावहम्। यानि नामानि कौनानि विख्यातादि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूते। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो नष्टप्तदा देवो भगवान् देवकीसुतः। अमृतां सुद्भवो बीजं शक्तिर्देवकीनन्दनः तिसामाहृदयं तस्य स्यान्त्यक्ते विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणदेवता अमृतां सुभवो पारुतिबीजं देवकीनन्दनषष्ठेति शक्तिः उद्भवशोभनो देविति परमो मन्त्रः। शङ्खबृन्नन्दकी चक्रीदिकीलकं साङ्कदन्वा कदादरिद्यस्त्रं रक्ताङ्गपाणिरक्षोऽपीति नेत्रं सामा सामगसामेति कवचम् आनन्दं परब्रह्मेति योनिः रुदसुदर्शनकालेति दिग्बन्तः श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुपीठे सहस्रनाम जपे विनियोगः। ध्यानम् क्षीरोदन्वृत्प्रदेशे श्रीमेलविलसत्सैकते मौक्तिकानां मालाक्लुप्तासनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरप्रैदप्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्देनः पुनीयातरिणैन कदाचङ्गपाणिर्मुकुन्दः। भूपादौ यस्य नाभिर्वीदसुरनिलसन्दसूर्योच्चनेत्रे कर्णावासासुरचर्मुमपि दहनो यस्य वास्तेयमक्तिः। अन्धस्तं यस्य विश्वं सुरनरकको भोगिगन्धर्वदैत्यैः चित्रं रम्रमदेदं तृणवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताहारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं। लक्ष्मीकान्तं कमलनयनं योगहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। मेघश्यामं बीदकौसयवासं श्रीवत्साङ्गं कौस्तुभोपासिताङ्गं पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानामादिभूताय भूप्रते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। चचङ्गचक्रं चकरीडकुण्डलं सबीदवस्त्रं सरसिरुगेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। हरिः ओम्। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृत्पावो भूतात्मा भूतपावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शिवस्थाणुर्भूतादन्निरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादनजनो दादा विदादा तातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरो ध्रुवः अग्राह्यः कृष्णो लोहिदाक्षप्रदत्तनः प्रभूतस्रगुप्तामपवित्रं मङ्गलं वरम्। ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी तन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादक्षः कृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेदा प्रजाभवः असंवत्सरो व्यालप्रत्ययः सर्वदर्शनः अज सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः विशाखप्रमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघपुण्डरीकाक्षो विश्वकर्मा विशाकृतिः रुद्रो बहुचरा पप्रुर्विश्वयोनः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्को वेदाङ्को वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृदाकृतः चतुरात्मा चतुर्व्यूह चतुर्दंश चतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनको विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनप्रांसुरमोघशिरुज्जितः अधीन्तः सङ्कः दुदात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अदिन्त्रियो महामायो महोत्साहो महाफलः महाबुद्धिर्महावीर्यो महाशक्तिर्महात्युतिः अनिदेशवपुः श्रीमान् अमेयात्मा महातत् महेश्वासो महीभर्ता श्रीनिवासस्तदाङ्कतिः अनिरुद्धः गोविन्दो गोविताम्पतिः मरीचिर्तमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः पद्मनाभः प्रजापतिः अमृत्युः सर्वदुःसिंहः सन्ताता सन्तिमान् स्थिरः अजो दुर्मशनः शास्ता विश्रुतात्मा सुरारिः गुरु गुरुतमो तामः सत्यः सत्यपराक्रमः निमिषो निमिषस्रक्ति वासस्पतिरुतारतिः अग्रणीघ्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्ष सहस्रबाध आवर्तनो निवृत्तात्मा संवृतः सम्प्रमत्तनः असंवत्तगोवग्निरणिलोतरणीतरः सुप्रसादप्रसन्नात्मा विश्वतृप्तिस्वभुक्तिभुः सक्कत्ता सुदस्साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थसिद्धसङ्कल्पसिद्धिदसिद्धिसाधनः विषाही वृषभो विष्णुर्वृषभर्वा विशोदरः वर्धनो वासात्मा प्रदापनः रुद्रस्पष्टाक्षरो मन्त्रसन्त्रां सुर्भास्करत्युतिः अमृतां सुद्भवो भानुससबिन्दुः सुरेश्वरः औषधं जगदस्येदुः सत्यधर्मपराक्रमः। भूतपव्यपवन्नादपवनपावनो नलः। कामः कामकान्तः कामकामप्रदप्रभुः। युगादिकृत्युगावत्तो नैकमायो महासनः। अत्रस्यो व्यक्तरूपस्य सहस्रजिदनन्दजित्। इष्टो वृष्यशिष्टेष्टजिगण्डीनौषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्छिदप्रदिदप्राणप्राणदो वासवानुजः। अभामिर्दिष्टानामप्रमत्तप्रतिष्ठितः। स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः। वासुदेवो बृहत्पारादिदेवपुरन्दरः। अशोकस्तारणस्तारसूरसौरजनेश्वरः। अनुकूलः सदावत्तः पत्नी पद्मनिवेक्षणः। पद्मनाभो अरविन्दाक्ष पद्मगर्भः शरीरबृहत्। मातिरुत्तो वृत्तात्मा महाक्षो गरुडध्वजः। अदलसरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समिदञ्जयः। विक्षरो रोहितो माकुर्हेदो दामोदरः सः। महीधरो महाभागो वेगवानमिदासनः। उद्भवः शोभनो देवः श्रीकर्परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः। परति परमस्पष्टदुष्टपुष्टसुभेक्षणः। रामो विरामो विरदो मार्को नयो नयो नयः। वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठपुरुषप्राणप्राणदप्रणवप्रदुः। हिरण्यगर्भशत्रुघ्नो व्याप्तो वायरदो सजः। हृदसुदर्शनकालपरमेष्टि परिग्रहः। उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्तावरस्तानो प्रमाणं बीजमव्ययम्। अर्धो नर्धो महाकोशो महाभोगो महाधनः। अनभिन्नस्तविष्टो धर्मयुगो महामगः। नक्षत्रनेव नक्षत्री शमः श्यामः समीयनः। यज्ञयज्ञो महेशः सदाङ्कुदिः। सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुहृदः सुमुखः सूक्ष्मः सुकोशः सुगतः सुहृद्। मनोहरोजितक्रोधो वीरबाहुर्विदारणः। स्वापनस्वसो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भोदनेश्वरः। धर्मकृद्ब्रह्मकृद्धमी सहसक्षरमक्षरम्। अविज्ञादा सहस्रां सर्वदादाकृतलक्षणः। तपस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृत्पोक्ता कपीन्द्रो पूरिदक्षिणः। सोमभौमदपः सोमपूजित्पुरुषोत्तमः। विनयोजे शक्तिसन्तो दधार सात्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। अम्बो निधिरनन्दात्मा महोदशयोन्दकः। अजो माह स्वापाव्योजितामृतप्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः। मत्स्य कपिलाचारकृतज्ञो मेदिनीपतिः। त्रिपदस्य सातक्षो महासिंहकृदान्तकृत्। महावराहो गोविन्द सुषेण कनकाङ्कति। गुह्यो कपीरो गहनो गुप्तचक्रगदाधरः। वेदास्वाङ्कोजितकृष्णो दृढसङ्कक्षणोच्युतः। वरणो वारणो वृक्षपुष्कराक्षो महामनाः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुगतिसत्तमः। सुधन्वा कण्डपरशुतारुणो द्रविणप्रदः। दिवस्पृक् सर्वदृग्व्यासो वासस्पतिरयो निजः। त्रिसामा सामगः सामनिर्वाणं भेषजं विशक्। सन्न्यासकृत्समस्सान्तो निष्ठा शान्तिपरायणम्। सुबाङ्कः सान्तितः षष्ठा कुमुदकुवलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ते निवृत्तात्मा संक्षेत्ता क्षेमकृशिवः। श्रीवक्षवक्षा श्रीवास श्रीपति श्रीमदाम्बरः। श्रीधर श्रीसश्रीनिवास श्रीनिधि श्रीविभावनः। श्रीधर श्रेयर श्रेय श्रीमान् लोकत्रयाश्रयः। स्वक्षस्वङ्गसदानन्दो नन्दे ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिचिह्नसंशयः। उत्तीर्णः सर्वदः चक्षुरणीश शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विसोगसोगनाशनः। अच्छिष्मानच्चिदकुम्भो शुद्धात्मा सर्वसत्रं प्रदां वरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो कदाकजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्पावच्चतुर्वेदविदेकबात्। समावर्तो निवृत्तात्मा दुर्जयो दुरुदिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः। सुबाङ्को लोकसारङ्गस्तन्दुस्तन्दुवर्तनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृदाकमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाचसनशृङ्गी जयन्ति सर्वविजयी। सुवर्णबिन्दुरक्षोभ्य सर्वकाकेश्वरेश्वरः। महाहितो महाकर्तो महाभूतो महानिधिः। कुमुदकुन्दरकुन्दपच्चन्यपावनो निलः। अमृतांसो मृदबहुः सर्वज्ञः सर्वतो मुखः। सुलभः सुहृदः सिद्धः सच्चिदसत्तदाबनः। नक्रोदोदुम्बरो स्वच्छचानूनादिशूदनः। सहस्राक्षः सप्तजिह्वः सप्तैदा सप्तवाहनः। अमूर्तिरणकोचिन्त्यो भयकृद्भयनाशनः। अनुबृहत्कृशिस्थूलो गुणबृन्निर्गुणो महान्। अच्युतस्वदस्वासः प्राक्कंस्यो वंशवर्तनः। पारपृङ्कदिदो योगी योगी स सर्वकामदः। आश्रमशमनः श्यामः सुपर्णो वायुवाहनः। धनुधरो धनुर्वेदो दण्डो दमीदादमः। अपराजितः सर्वसुहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः। अपप्रायप्रियाहोः प्रियकृत्प्रीतिवर्धनः। विहाय सगतिर्ज्योतिःसुरुचिर्हुतभुक्तिभुः। रविर्विलोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुक्भोक्ता सुखदो नैकतो गजः। अनिर्भिन्नसदामर्षि लोकाधिष्ठानमद्भुतः। सनातनकमः कपिलः कपिरव्ययः। स्वस्तितः स्वस्तिदृक् स्वस्ति भुक् स्वस्ति दक्षिणः। अरौद्रकुण्डली चक्रे विक्रमयूधशासनः। सप्ताधिकः सप्तसहस्रसर्वरीकरः। अक्रूरपेशलो दक्षो दक्षिणः शमिनां वरः। उद्वत्तमो वीदभयपुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःसर्पनाशनः। वीरः लक्ष्मणः जीवनं पर्यवस्थितः। अनन्तरूपो नन्दश्रीमन्युर्भयावहः। चतुरश्लोकवीरात्मा विदिशो व्यादिशो दिशः। अनादरपूर्वो लक्ष्मी सुवीरो रुचिराङ्कदः। जननो जनजन्मादर्भीमो भीमपराक्रमः। आदारनयो दादा पुष्पहास प्रजागरः। ऊर्ध्वगः सप्तदाचार प्राणदप्रणवपनः। प्रमाणं प्राणनिलय प्राणप्रप्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः। पूर्वस्वस्तुरुस्तारः सविता प्रमिदामहः। यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः। यज्ञप्रत्यज्ञकृत्यज्ञी यज्ञभुक्यज्ञसाधनः। यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नाद एव च। आत्मयो न स्वयं जातो वैकानसामकायनः। देवकीनन्दनशिष्टाशिति स पापनाशनः। चङ्गबृन्नन्दकी चक्री साङ्कदन्वाकदादरः। रताङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। श्रीसर्वप्रहरणायुधो नमः इति। वनमाली कदीचाङ्गी चङ्गी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुर्वासुदेवोऽपि रक्षतु। वनमाली कदीचाङ्गी चङ्गी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुर्वासुदेवोऽपि रक्षतु। वनमाली कदीचाङ्गी चङ्गी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुर्वासुदेवोऽपि रक्षतु। इति तं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं। यैतं शृणुया नित्यं यस्यापि परिकीर्तयेत्। नासुपं पाप्म्या किंच सोमुद्रेह समानवः। वेदान्तको ब्राह्मणस्य सत्रियो विजयी भवेत्। वैश्योधनसमृद्धः स्यात् सूत्रसुमवाप्नुयात्। धर्माति प्राप्नुयात् धर्मात्ताति चात्माप्नुयात्। कामानवाप्नुयात् कामी प्रजाति चाप्नुयात् प्रजाम्। भक्तिमानस्य दोताय शुचिसत्कदमानसः। सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। यः प्राप्नोति विपुलं याति प्राधान्यमेव च। असलं श्रेयमाप्नोति श्रेयः प्राप्नोत्युत्तमम्। न भयं क्वचितां नोदि वीर्यं तेजस्स विन्दति। भवन्ति रोको दुरिमान् फलरूपगुणान्वितः। रोकातो मुच्यते रोका बत्तो मुच्येत बन्धनात्। भयामुच्येत बीरस्तु मुच्येत बन्धापदः। दुर्गा निजरत्यासु पुरुषपुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। सर्वपापविदुत्तात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानामसुदं विद्यते क्वचित्। जन्म मृत्युजरा व्याधि भयं नैवोपजायते। इमं समदीयान श्रुत्वा भक्तिसमन्वितः। युज्येदात्मा सुखशान्ति श्रीतदि स्मृतिकीर्तिभिः। न क्रोधो न समात्सर्यं न लोभो नासुभामतिः। भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। दौश्चन्दाकनक्षत्रं कन्दिसो भूर्महोदधिः। वासुदेवस्य वीरेण वृतानि महात्मनः। असुरासुरगन्धर्वं जयजोरगराक्षसं जगद्वसे वदेदं कृष्णस्य ससरासरम्। इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं त्रिधिः। वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञेव च। सर्वागमानामाचारप्रथमं परिकल्पते। आसारप्रदवो धर्मो धर्मस्य प्रपुरच्युतः। ऋषियपितरो देव महाभूतानि दादवः। जङ्गमां जङ्गमं जेदं जगन्नारायणोद्भवम्। योगज्ञानं तदा साङ्ख्यं विद्या शिल्पादिकर्म च। वेदाशास्त्राणि विज्ञानं एतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूताननेकजः। त्रीन् लोकान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्ययः। इमं सवं भगवतो विष्णोर्व्यासेन कीर्तितं। पठेत्यैष्यत् पुरुषश्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगदप्रमव्ययं। भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। न ते यान्ति पराभवं नमः इति। अर्जुन उवाच। पद्मपद्रविशालाक्ष पद्मनाभसुरोत्तमा। भक्तानां रक्तानां त्राता भव जनार्दना। श्रीभगवानुवाच। यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डवः। सोऽहमेकेन श्लोकेन सुदयेव न संशयः। सुदयेव न संशयो नमः इति। व्यास उवाच। वासनात् वासुदेवस्य वास्यं जगत्त्रयं। सर्वभूतविशासोऽसि वासुदेव नमोऽस्तुते। श्रीवासुदेव नमोऽस्तु नमः इति। पार्वत्युवाच। केनोपायेन लघुना विष्णोर्नाम सहस्रकं। पच्यते पण्डिते नित्यं सोढुमिच्छाम्यहं प्रभो। ईश्वर उवाच। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वराननों नमः इति। ब्रह्म उवाच। नमो सुदन्ताय सहस्रमूर्ते सहस्रपादाशिरोरुबाहवे। सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगतारिणे नमः। श्रीसहस्रकोटियुगतारिणे नमो नमः इति। सञ्जय उवाच। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः। तत्र श्रीविजयो भूतद्वानि धर्मधर्मम। श्रीभगवानुवाच। अनन्या चिन्तयन्तो मां ये जनं पर्युवासते। तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां। धर्मसंस्थापनाय सम्भवामि युगे युगे। आत्ता विषन्नाशिलासपीता कोरेशव्यादशवर्तमाना। सङ्कीर्तनाराय सप्तमातृ विमुक्तदुःखा सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रिय वा बुद्ध्यात्मना वा प्रकृते स्वभावात्। करोमि यत् सकलं परस्मै नारायणाय समर्पयामि।